श्री नागेश्वर स्तुतिः। यो देवः सर्वभूतानाम् आत्मा ह्याराध्य एव च गुणातीतो गुणात्मा च स मे नागः प्रसीदतु। हृदयस्थोऽपि दूरस्थः मायावी सर्वदेहिनां योगीनां चित्तगम्यस्तु स मे नागः प्रसीदतु। सहस्रशीर्षः सर्वात्मा सर्वाधारः परः शिवः महाविषस्य जनकः स मे नागः प्रसीदतु। काद्रवेयो महासत्त्वः कालकूटामुखाम्बुजः सर्वाभीष्टप्रदो देवः स मे नागः प्रसीदतु। पाताळानीलयो देवः पद्मनाभसुखप्रदः सर्वाभीष्टप्रदो यस्तु स मे नागः प्रसीदतु। नागनारीरतो दक्षो नारदादिषु पूजितः सर्वारिष्टहरो यस्तु स मे नागः प्रसीदतु। पृदाकुदेवः सर्वात्मा सर्वशास्त्रार्थपारगः प्रारब्धपापहन्ता च स मे नागः प्रसीदतु। लक्ष्मीपतेः सपर्यङ्कः शम्भोः सर्वाङ्गभूषणः यो देवः पुत्रदो नित्यं स मे नागः प्रसीदतु। फणीशः परमोदारः शापपापनिवारकः सर्वपापहरो यस्तु स मे नागः प्रसीदतु। सर्वमङ्गलदो नित्यं सुखदो भुजगेश्वरः यशः कीर्तिं च विपुलां श्रियमायुः प्रयच्छतु। मनोवाक्कायजनितं जन्म जन्मान्तरर्जितं यत्पापं नागदेवेश विलयं यातु सम्प्रति। नीरोगं देहपुष्टिं च सर्ववश्यं धनागमं पशुधान्याभिवृद्धिं च यशोवृद्धिं च शाश्वतं परवाक्स्तम्भिनीं विद्यां वाग्मी त्वं सूक्ष्मबुद्धितां पुत्रं वंशकरं श्रेष्ठं देहि मे भक्तवत्सला। इति श्रीनागेश्वर स्तुतिः।